మన తెలుగు నూతన సంవత్సరం అయినటువంటి శ్రీ క్రోధి నామ సంవత్సరం ఉగాది సందర్భంగా వేద పండితులు ఆంధ్ర సీఎం మన జగనన్నని దంపతులను ఆశీర్వదించడం జరిగింది. वस्त्राणि वेवसावधादेव रक्षिद्रामन्दवो हसर्गाः अवादितमृतानि विष्णत्तेन मित्रावरुणादते तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमः स्मर्यान्ना श्रीरङ्गीर्तये देता एव देवता प्रीणादे पर्याप्त्यानन्दरायाय सर्वस्तोमोति रात्रौ उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्ति श्रीनिवासः कुलदैवतन्नः श्रीनिवास परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा धारलक्ष्मीः वंशाभिवृद्धिरस्ति भवन्तः श्रीमन्तो महान्तोन गृह्णन्तु श्रीमन्तो महान्तोन गृह्णन्तु यजमानस्य पुनः पुनः अधिकार योग्यता सिद्धिरस्ति भवन्तः श्रीमन्तो महान्तोन गृह्णन्तु पुनः पुनः राज्याधिकार योग्यता सिद्धिरस्ति भवन्तः श्रीमन्तो महान्तोन गृह्णन्तु राजपीड़ा निवृत्ति द्वारा महाराज अखंड ऐश्वर्य योग्यता फल सिद्धि द्वारा महाराज योग्यता फल सिद्धिरस्तु आचंद्राकं कीर्ति उदिता सिद्धिरस्तु अधिकार प्राप्ति योग्यता फल सिद्धिरस्तु राजपीड़ा निवृत्तिरस्तु అందరికీ తెలుగు నూతన సంవత్సర శుభాకాంక్షలు.